श्रीमन्महामङ्गलमूर्तये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीविश्वावसुनामसंवत्सरस्य दक्षिणायणे हेमन्तऋतु पौषमासे शुक्लपक्षे अद्य अष्टमी उपरि नवम्यां तिथौ वासराद्वासरस्तु भानुवासरयुक्तायाम् अधिदिवसनक्षत्रे रेवतीनक्षत्रे महानक्षत्रे मूलानक्षत्रे धनस्थिते श्रीसूर्ये मीनस्थिते चन्द्रे कर्कस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु वरियाननामयोगे भवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कारसिद्धिं च पञ्चकफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत्। शुभं ब्रूयात्। लोका समस्ता सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।